श्रीगणाधिप पंचरत्नस्तोत्रम् सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम् सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम् सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये चकासतं चतुर्भुजैर्विकासि पद्मपूजितम् प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम् श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम् रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रवीतवैभवाजवात् चिरायुषोऽधिकश्रियः सुसूनवो न संशयः सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम् गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम् गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम् सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम् सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये चकासतं चतुर्भुजैर्विकासि पद्मपूजितम् प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम् श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम् रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रवीतवैभवाजवात्
चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम्। गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम्। गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम्। सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम्। सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये। चकासतं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम्। नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजम्। कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम्। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम्। रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये। गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः। भवन्ति ते विदां पुरः प्रवीतवैभवाजवात् चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम्। गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम्। गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम्। सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम्। सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये। चकासतं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम्। नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजम्। कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम्। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम्। रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये। गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः। भवन्ति ते विदां पुरः प्रवीतवैभवाजवात्
चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितम् सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम्। गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम्। गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम्। सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम्। सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये। चकासतं चतुर्भुजैर्विकासि पद्मपूजितम् प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम्। नराधिपत्वदायकं स्वरादिलोकनायकम् ज्वरादिरोगवारकं निराकृतासुरव्रजम्। कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम्। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम्। रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये। गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः। भवन्ति ते विदां पुरः प्रवीतवैभवाजवात् चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितम् सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम्। गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम्। गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम्। सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम्। सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये। चकासतं चतुर्भुजैर्विकासि पद्मपूजितम् प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम्। नराधिपत्वदायकं स्वरादिलोकनायकम् ज्वरादिरोगवारकं निराकृतासुरव्रजम्। कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम्। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम्। रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये। गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः। भवन्ति ते विदां पुरः प्रवीतवैभवाजवात्
चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम्। गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम्। गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम्। सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम्। सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये। चकासतं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम्। नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजम्। कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम्। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम्। रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये। गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः। भवन्ति ते विदां पुरः प्रवीतवैभवाजवात् चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम्। गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम्। गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम्। सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम्। सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये। चकासतं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम्। नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजम्। कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम्। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम्। रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये। गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः। भवन्ति ते विदां पुरः प्रवीतवैभवाजवात्
चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितम् सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम्। गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम्। गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम्। सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम्। सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये। चकासतं चतुर्भुजैर्विकासि पद्मपूजितम् प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम्। नराधिपत्वदायकं स्वरादिलोकनायकम् ज्वरादिरोगवारकं निराकृतासुरव्रजम्। कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम्। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम्। रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये। गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः। भवन्ति ते विदां पुरः प्रवीतवैभवाजवात् चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितम् सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम्। गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चका नमामि तं गणाधिपं कृपापयः पयोनिधिम्। गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम्। सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम् शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम्। सुकादिमन्निवन्दितं गकारवाच्यमक्षरम् प्रकाममिष्टदायिनं सकामनम्रपङ्कये। चकासतं चतुर्भुजैर्विकासि पद्मपूजितम् प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम्। नराधिपत्वदायकं स्वरादिलोकनायकम् ज्वरादिरोगवारकं निराकृतासुरव्रजम्। कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः हृदा सदा विभावितं मुदा नमामि विघ्नपम्। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम्। रमाधवादिपूजितं यमान्तकात्मसम्भवम् समाधिसङ्गणप्रदं नमाम्यहं विभूतये। गणाधिपस्य पञ्चकं नृणामभीष्टदायकम् प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः। भवन्ति ते विदां पुरः प्रवीतवैभवाजवात्
चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम्। गिरा गुरुं श्रिया हरिं जयन्ति यत्पदार्चका। नमामि तं गणाधिपं कृपापयः पयोनिधिम्। गिरीन्द्रजामुखाम्बुजप्रमोददानभास्करम् करीन्द्रवक्त्रमानताघसङ्घवारणोद्यतम्। सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततम्। शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम्। सुकादिमन्निवन्दितं गकारवाच्यमक्षरम्। प्रकाममिष्टदायिनं सकामनम्रपङ्कये। चकासतं चतुर्भुजैर्विकासि पद्मपूजितम्। प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम्। नराधिपत्वदायकं स्वरादिलोकनायकम्। ज्वरादिरोगवारकं निराकृतासुरव्रजम्। कराम्बुजोलसत्श्रीणिं विकारशून्यमानसैः। हृदा सदा विभावितं मुदा नमामि विघ्नपम्। श्रमापनोदनक्षमं समाहितान्तरात्मनाम्। सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपम्। रमाधवादिपूजितं यमान्तकात्मसम्भवम्। समाधिसङ्गणप्रदं नमाम्यहं विभूतये। गणाधिपस्य पञ्चकं नृणामभीष्टदायकम्। प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः। भवन्ति ते विदां पुरः प्रवीतवैभवाजवात्। चिरायुषोऽधिकश्रियः सुसूनवो न संशयः। इति श्री गणाधिप पंचरत्नस्तोत्रम् श्री गणेशार्पणमस्तु। ओम श्री गणेशाय नमः।